नमस्ते। नमस्ते आचार्य। नमस्ते महोदय। नमस्ते। नमस्ते आचार्य। श्री गुरुभ्यो नमः। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। गतवर्गे कृष्णः बलरामेण सह मथुरापुरं प्रविशति। अनन्तरं कंसस्य संहारं कृत्वा कारागृहात् मातापितरौ मोचयति। अपि च तत्र कृष्णस्य प्रार्थना अपि अस्माभिः श्रुता अस्ति। एकः पुत्रः कथं पित्रोः सेवां कुर्यात् इत्यादि विषये वयं श्रीमद्भागवतस्य आधारेण दृष्टवन्तः। अत्र अग्रे किञ्चित् गच्छामश्चेत् तदनन्तरं रामकृष्णयोः उपनयनसंस्कारः प्रवर्तते। उपनयनसंस्कारस्तु एतदर्थमेव अस्ति, गुरुसमीपे गमनार्थम्। अतः एव उपनयनम् इति तस्य नाम अस्ति। उप इत्यस्य समीपम् इत्यर्थः, नयनं नाम गमनं। गुरोः समीपे गच्छति, उपनयनसंस्कारं समाप्य वटुः गुरोः समीपं गच्छति इति कारणेन तस्य नाम अस्ति उपनयनम् इति। अन्योप्यर्थः वर्तते, यदा अस्माकं नयनं पुरतः विद्यमानं वस्तु द्रष्टुं न शक्नोति, तदा वैद्यः अस्माकं कृते एकम् उपनेत्रं ददाति। उपनेत्रं नाम उपनयनं ददाति। तर्हि किमर्थम् उपनयनं तस्य नाम इत्युक्ते, एतत् चर्ममयं नेत्रं भगवन्तं द्रष्टुं न शक्नोति। अनेनैव स्वचक्षुषा इति कृष्णः वदति अर्जुनं प्रति, अनेनैव चक्षुषा मां द्रष्टुं न शक्नोषि, दिव्यं ददामि ते चक्षुः। नाम एतन्नेत्रं यदा भगवन्तं द्रष्टुम् असमर्थं भवति, तर्हि किञ्चित् उपनेत्रम् आवश्यकं खलु। अतः वेदः इति नेत्रं, तेन नेत्रेणैव, वेदः इति नेत्रेण एव भगवन्तं द्रष्टुं शक्नोति इति कारणेन अस्य नेत्रस्य किञ्चित् बलं वर्धयितुम् उपनयनम् इति संस्कारः, यथा अस्माकं दैनन्दिनजीवने उपनेत्रं कार्यं करोति, स्पेट्स् कार्यं करोति, तद्वत्
उपनयनसंस्कारोऽपि कार्यं करोति इति कारणेन तत्र उपनयनम् इति संस्कारः विहितः वर्तते। अतः उपनयनं समाप्य रामकृष्णा उभावपि अवन्ति इति पुरे गुरुः आसीत्। तस्य नाम अत्यन्तं प्रसिद्धं सान्दीपिनिः इति। तस्य गोत्रं काश्य इति गोत्रम् इति कारणेन काश्यगोत्रोत्पन्नं सान्दीपिनि आचार्यं प्रति अध्ययनार्थं गतवन्तः। तत्र अत्यन्तं श्रद्धया, यथा प्रतिदिनम् अहं वदन्नस्मि मर्त्यावतारस्त्विह मर्त्यशिक्षणम् इति, गुरुकुले अध्ययनम् इत्युक्ते आचार्यदेवो भव इति यथा उक्तमस्ति, आचार्यम् एव गुरुत्वेन स्वीकृत्य तत्र देवत्वेन स्वीकृत्य तत्र अध्ययनं, तद्वत् मनुष्यरूपेण अवतीर्णौ इमौ देवौ गुरौ देवभावनां कृत्वा अध्ययनं कृतवन्तः। एतद् आश्चर्यं भवति। अहोरात्रैः चतुष्षष्ट्या संयतौ तावतीः कलाः। कियत्पर्यन्तं तेषाम् अध्ययनम् आसीत् इत्युक्ते 64 दिनपर्यन्तं, नाम ओन्ली 64 डेस्, मासद्वयमिति चिन्तयन्तु। मासद्वये सर्वाः अपि कलाः तौ अधीतवन्तौ। कति कलाः वर्तन्ते? 64 कलाः। अतः 64 कलाः 64 दिवसेषु अधीत्य समापितवन्तौ। एतदपि आश्चर्यं। सामान्यतया कश्चन पुरुषः 12 वर्षाणि स्वीकरोति एतत् सर्वं पठितुम्। अपि च सर्वोऽपि सर्वाः कलाः पठति इति नियमः नास्ति। कस्यचन कृते केवलं सङ्गीतं फलति, कस्यचन कृते अन्या कला फलति। परन्तु 64 अपि कलाः केवलं 64 दिवसेषु एते समापितवन्तौ इति अत्यन्तम् आश्चर्यं जायते। परन्तु केचन भवन्ति खलु सर्वदा कुचोद्यं कुर्वन्ति। भगवतः अवतारभूतौ खलु, तर्हि कथं 64 दिनानि अपेक्षन्ते इत्यपि केचन प्रश्नान् पृच्छन्ति। उत्तरं तावत् एवमस्ति, यदि गुरुः 64 दिनानाम् अपेक्षया ऊनदिवसेषु अपि सः बोधयति, तर्हि एतौ स्वीकर्तुं समर्थो आस्ताम्। परन्तु सः वक्तुं 64 दिनानि स्वीकृतवान् इति कारणेन एतौ तत्र 64 दिनानि तत्र उषित्वा अध्ययनं कृतवन्तौ, तावदेव। नाम अस्य अभिप्रायः सान्दीपनिमुनेः बोधयितुं तस्य कृते 64 दिनानि आवश्यकानि, तदर्थं तत्र उषितवन्तौ, एतयोः कृते न इत्यपि तादृशकुचोद्यस्य एकं सुष्ठु उत्तरम् अपि दातुं शक्यते। अस्तु, अध्ययनं समाप्तं। तर्हि अनन्तरं किं कर्तव्यम् इदानीम्? अनन्तरं तावत् आचार्याय प्रियं धनमाहृत्य आचार्यस्य कृते गुरुदक्षिणा दातव्या। तर्हि गुरोः समीपे एव पृष्टवन्तौ कीदृशी दक्षिणा अपेक्षते। सामान्यतया गुरुः किमपि न इच्छति। शास्त्रेषु एकः प्रवादः अस्ति, दक्षिणा ज्ञानसन्देशः। गुरुणा या विद्या उपदिष्टा वर्तते तस्याः विद्यायाः प्रसारः भवति चेत् गुरुः तुष्यति, तामेव सः गुरुदक्षिणारूपेण स्वीकरोति। परन्तु अत्र सान्दीपिनी आचार्यस्य कृते एका दक्षिणा अपेक्षिता आसीत्। सा च दक्षिणा एवमासीत्, सान्दीपिनेः आचार्यस्य एकः पुत्रः मृतः आसीत्। सान्दीपिनी आचार्यः पृच्छति, सान्दीपिनिः पृच्छति, मम पुत्रः मृतः, अतः मृतं पुत्रम् आदाय मम कृते दक्षिणारूपेण ददातु, गुरुदक्षिणारूपेण ददातु। अन्यः कोऽपि एतत् अङ्गीकर्तुमपि न शक्नोति। किमर्थं?
मृतं पुत्रं को वा आनेष्यति। परन्तु भगवान् सन्दीपिनी आचार्यः अपि जानाति महिमानम् अद्भुतं संलक्ष्य इति वर्तते तत्र। द्विजस्तयोस्तं महिमानमद्भुतं संलक्ष्य राजन् अतिमानुषीं मतिं। तयोः महिमा अद्भुतः अस्ति इति सः जानाति। इति कारणेन मनुष्येण कर्तुं मनुष्येण प्रत्यर्पयितुं यत् असाध्यमस्ति तादृशीं दक्षिणां सः याचते सन्दीपिनी आचार्य। अतः एव अतिमानुषीं। तदनन्तरं कृष्णः तस्य कृतेपि आम् इति अङ्गीकृतवान्। प्रभासक्षेत्रं प्रति गतवान्। प्रभासक्षेत्रे तत्र पुत्रः मृतः आसीत्। तस्य सः अपमृत्युना मृतः आसीत्। कश्चन असुरः आसीत्, तस्य नाम शङ्खः इति तस्य नाम। शङ्खः इति नामानम् असुरं संहृत्य तस्य देहादेव सः शङ्खं स्वीकृतवान्। वयं वदामः खलु पाञ्चजन्यं विनद्योच्चैः। सः शङ्खं पाञ्चजन्यशङ्खं ततः एव स्वीकृत्य तमेव शङ्खं तत्र यमपुर्यां तमेव शङ्खं पूरितवान्। यमः आश्चर्येण अत्र आगतः। किमर्थमित्युक्ते ये भूलोके एतादृशं कोलाहलं कुर्वन्ति ते सर्वेपि अत्र यमपुर्याम् आगच्छन्ति। यमपुरीमपि आगत्य को वा कोलाहलं करोति इति पश्यति। साक्षात् कृष्णः एव तत्र शङ्खं पूरयन्नस्ति। तं स्वसिंहासने उपविश्य तस्य पुत्रं समर्पयति यमदेवः। तदनन्तरं तादृशं मृतपुत्रं स्वीकृत्य दक्षिणारूपेण ददाति। नाम कृष्णस्य सर्वापि क्रिया अतिमानुषी क्रिया। सः क्षीरं पिबति इति आरभ्य यां काञ्चन क्रियां वयं पश्यामः, वयं चिन्तयामः, सर्वापि क्रिया अतिमानुषी क्रिया आसीत्। मनुष्यैः कर्तुं सा क्रिया न शक्यते एव। कदाचित् सः वनाग्निं पिबति, कदाचित् सः उष्णम् अत्युष्णं क्षीरं पिबति। एतत् सर्वं किं सूचयति? सः सामान्यः मनुष्यः नास्ति, साक्षात् भगवान् एव अस्ति इति सूचयति। परन्तु भगवान् मनुष्यरूपेण अवतीर्य अस्मान् बोधयति इति भगवतः वैशिष्ट्यम्। एवं रीत्या अध्ययनं, 64 दिवसेषु अध्ययनम् एतदपि अतिमानुषमस्ति, मनुष्यैः कर्तुं न शक्यमस्ति। एवं गुरुदक्षिणा समर्पणम् अपि अतिमानुषमस्ति। तदनन्तरं जरासन्धेन सह श्रीकृष्णस्य युद्धं भवति। किमर्थं युद्धं भवति इत्युक्ते जरासन्धस्य द्वौ पुत्र्यौ आस्ता। तयोः नाम अस्ति अस्तिः प्रास्तिः इति। अस्ति प्रास्ति एते उभे अपि कंसस्य पत्न्यौ आस्ताः। यदा कंसः श्रीकृष्णेन संहृतः तदा एते उभे अपि गत्वा जरासन्धस्य समीपे एतत् सर्वं वदन्ति। तदा जरासन्धः अत्यन्तं क्रुद्धः भवति। मम पुत्र्योः कृते वैधव्यं प्रापितवान् कृष्णः, तस्य अहं संहारं कर्तुम् इच्छामि। सः सिंहासने उपविष्टः आसीत्। तस्य हस्ते एका गदा आसीत्। गदायाः वैशिष्ट्यं किमित्युक्ते सः यस्य शिरसि एषा गदा पतेत् इति इच्छति, इतः एव यदि प्रहारं करोति तर्हि सा गदा गत्वा तस्य शिरसि पतति स्म। परन्तु तेन एतदेव ज्ञातव्यमासीत्, सः कियत् दूरे अस्ति।
कति योजनानि दूरे अस्ति। इदानीं सः इच्छति जरासन्धः श्रीकृष्णः नाम मथुरापट्टणं कियत् दूरे अस्ति इति यदि जानाति, स्वपट्टणात् मथुरापुरं कियत् दूरे अस्ति इति जानाति, तत् उक्त्वा एतावत् दूरे अस्ति इति ज्ञात्वा यदि तस्य प्रहारं करोति तर्हि तस्य शिरसि एषा गदा पतति। परन्तु कथं ज्ञातव्यं कियत् दूरे अस्ति मथुरापट्टणम् इति? तदानीमेव नारदमुनिः तत्र आगच्छति। सः नारदमुनिं पृच्छति कियत् दूरे अस्ति मथुरापट्टणं? नारदमुनिः वदति 100 योजनानि दूरे अस्ति मथुरापट्टणं। सः किं कृतवान्? शतवारं तत् प्रदक्षिणाकारेण परिवर्तनं कृत्वा गदां सः क्षिप्तवान्। परन्तु मथुरापट्टणम् इतोपि एकयोजने दूरे आसीत्। ततः पूर्वमेव एषा गदा पतिता। कुत्र पतिता? मथुरायाः एकयोजनात् पूर्वम् एका राक्षसी उपविष्टा आसीत्। तस्याः नाम जरा इति। नाम अयं जरासन्धः खलु। जरा इति राक्षस्या एव अस्य सन्धानं जातमासीत्। यदा अयं जातः जरासन्धः यदा जातः भागद्वयेन जातः। तस्य 2 मातरौ आस्ताम्। फलस्य एकं भागं एका माता भक्षितवती, अपरञ्च भागम् अपरा माता भक्षितवती इति कारणेन तदनुसारेण जरासन्धस्य एकः भागः एकस्यां मातरि उत्पन्नः, अपरः भागः अपरस्यां मातरि उत्पन्नः। तदनन्तरं तस्य पिता बृहद्रथः इति तस्य पिता, जरासन्धस्य पिता, सः पश्यति, अरे एतादृशं देहं भागद्वयेन आगतम्, एतेन किं वा कर्तुं शक्यते इति नगरात् बहिः क्षिप्तवान्। एषा जरा इति राक्षसी आसीत् खलु, सा एवमेव शरीराणि मृतशरीराणि भक्षयन्ती आसीत्। तत्र आगत्य पश्यति, एवमेव सा योजयति। यदा योजितवती तदा चैतन्यम् आगतं, शिशुः रोदनं कर्तुम् आरभते। पुनः सः बृहद्रथः आगत्य तं शिशुं गृहं प्रति नयति। एतत् सर्वं सर्वदा तस्य मनसि भवेत्, ज्ञापकं चिह्नं भवेत् इति कारणेन तस्य शिशोः नाम कृतवान् जरासन्धः इति। वस्तुगत्या तस्य नाम बार्हद्रथः, बृहद्रथस्य पुत्रः इति कारणेन बार्हद्रथः इति तस्य नाम। परन्तु जरासन्धः इत्येव तस्य अत्यन्तं प्रख्यातिः अपि आगता। भवतु इदानीं किं, जरायाः शिरसि गदा पतिता, जरा अपि मृता। इदानीं जरासन्धः अत्यन्तं क्रुद्धः अभवत्। कस्मिन् विषये? नारदमुनौ अत्यन्तं क्रुद्धः अभवत्। किमर्थं? नारदमुनिः एकं योजनम् ऊनीकृत्य उक्तवान्। वस्तुगत्या 1 योजनम् आसीत्, परन्तु नारदमुनिः उक्तवान् 100 योजनम्। किमर्थम् एवम् उक्तवान्? असत्यं किमर्थम् उक्तवान्? भवादृशाः मुनयः एवम् असत्यं वक्तुं शक्नुवन्ति वा इत्यादिकम् आक्षेपं कृतवान्। नारदः वदति, भवान् सत्यं किम् इत्येव न जानाति, अतः आक्षेपं कुर्वन् अस्ति। सत्यं नाम किम्? सत्यं नाम मिथ्या न वक्तव्यम् इति कुत्रापि नास्ति भोः। सत्यं नाम मिथ्या अपि वक्तुं शक्यते। सत्यं वद इति श्रुतिः वदति चेत् सर्वदा मिथ्या न वक्तव्यम् इति नास्ति नियमः। कदाचित् मिथ्या अपि वक्तुं शक्यते। तर्हि सत्यं वद इत्यस्य अर्थः कः? सत्यं नाम किम्? सत्यं नाम यत् सतां हितम् अत्यन्तं तत्सत्यमिति कथ्यते। यस्य कथनेन, यस्य उच्चारणेन सज्जनानाम् अत्यन्तं हितं भवति तत् सत्यं भवति। नारदः चिन्तितवान्, अस्य हस्ते इयं गदा न भवेत्। अपि च नारदः एतदपि जानाति, जरासन्धः स्वकीयजीवने एकवारमेव तां गदां प्रयोक्तुं शक्तः। यदि एकवारं सः प्रयुङ्क्ते तदनन्तरं सा गदा पुनः न आगच्छति, नाम तादृशी शक्तिः नष्टा भवति।
नारदः चिन्तितवान् यदि अस्य हस्ते अस्ति इयं गदा भवति तर्हि कदाचिदपि क्लेशः एव, यस्य कस्यापि शिरसि पातयति इति न ज्ञायते। केचन देशाः वदन्ति खलु अस्माकं सविधे न्यूक्लियर् बाम्ब् अस्ति इति, कदा अस्माकम् अन्यस्य शिरसि पातयन्ति इत्येव न जानीमः। तथा अस्य हस्तेपि एषा गदा अस्ति, अन्यस्य शिरसि कदा वा स्थापयति इति न ज्ञायते। अतः एषा गदा व्यर्था भवतु इति मत्वा सज्जनानां हितार्थम् एकं मिथ्यावचनम् उक्तवान् नारदः। मिथ्यावचनमपि कदाचित् सत्यं भवति इति कारणेन नारदः वदति मया सत्यमेव उक्तमस्ति। अपि च मया यदुक्तं भवतः तत् सर्वथा न अवगतमेव। मम अभिप्रायः कः? 100 इत्यस्य अभिप्रायः कः? एकाधिकं शतं, तदपि 100 भवति संस्कृते समासं कुर्मश्चेत्। 100, 1 गुणितं 100 100, 1 अधिकं 100 100, तदपि 100 भवति। उभयमपि मध्यमलोपि समासः एव। तर्हि पूर्वमेव भवता प्रष्टव्यः आसीत्, केन अभिप्रायेण पृच्छति अत्र 1 गुणितं 100 100 वा 1 अधिकं 100 100 वा इति प्रष्टव्यमासीत्। परन्तु भवान् अत्यन्तं बुद्धिमान् अहमेव अस्मि इति मत्वा 100 वारं तत् भ्रामयित्वा स्थापितवान्। भवतः माता एव नष्टा अस्ति इति। एवं रीत्या ऋषयः मुनयः कदाचित् लोकान् एवम् उपकुर्वन्ति। सामान्यतः अस्माकं मनसि किं भवति? नारदः इत्युक्ते तत्र आगत्य कलहं जनयति, कलहप्रियः नारदः अस्ति। तथा नास्ति। सः लोकस्य कृते हितमपि करोति। नारदः इति शब्दस्य अर्थः कः? नारं नाम ज्ञानं ददाति इति नारदः। सर्वत्र गत्वा समीचीनं ज्ञानं तस्य कृते ददाति इति कारणेन सः नारदः। कलहं कारयति इति कारणेन नारदः नास्ति सः। एवं रीत्या तस्य गदा नष्टा। इदानीं सः प्रतिज्ञां करोति, यत्र उपविष्टः अस्ति तत्रैव सः प्रतिज्ञां करोति, अयादवीं महीं कर्तुं चक्रे परमोद्यमम्, भूमौ यादवाः एव न भवेयुः तथा अहं करोमि इति प्रतिज्ञां कृतवान्। तदनन्तरं सः अक्षौहिणीभिः 20 तिसृभिश्चापि संवृतः, नाम 23 अक्षौहिणी सेनाः स्वीकृत्य आगच्छति। 23 अक्षौहिणी सेना इत्युक्ते तस्य संख्या का भवति इति चिन्तय। सामान्यतया सेनायाः संख्याम् एवं कुर्वन्ति। प्रथमः भवति पत्तिः इति तस्य नाम। पत्तिः नाम पत्तौ सेनायाः एका संख्या पत्तिः। पत्तौ एकः गजः, एकः रथः, 3 अश्वाः, 5 पदचारिणः, एतत् सर्वं मिलित्वा 10 संख्या, तदेव पत्ति इति वदन्ति। अतः एव प्रायः तमिळ् भाषायामपि पत्तु इति वदन्ति। 10 कृते पत्तु इति वदन्ति। पत्ति इति संख्या अस्ति। एकः गजः, एकः रथः, 3 अश्वाः, 5 पदातयः, आहत्य 10 जनाः सन्ति इति कारणेन तस्य कृते पत्तिः इति नाम। यदि पत्तिः त्रिगुणिता भवति तस्य नाम अस्ति सेनामुखम्। सेनामुखं त्रिगुणितं सेनामुखम् एव तस्य नाम भवति गुल्मा इति। त्रिगुणितं गुल्मा तस्य कृते नाम भवति गणः इति। त्रिगुणितं गणः, त्रिगुणितः गणः वाहिनी इति तस्य नाम। त्रिगुणिता वाहिनी पृतना इति भवति। त्रिगुणिता पृतना चमूः इति भवति। त्रिगुणिता चमूः अनीकिनी इति भवति। एवं दशगुणा अनीकिनी अक्षौहिणी इति भवति। तर्हि आहत्य एका अक्षौहिणी इति यदि वदामश्चेत् तत्र अधः मया संख्या लिखिता अस्ति। तावन्तः गजाः भवन्ति, नाम 87,821 गजाः। तावन्तः गजाः, तावन्तः एव रथाः, अश्वाः
अश्वानां संख्यापि अधः दत्ता अस्ति। एवं पदातयः लक्षाधिकाः पदातयः एतन् मिलित्वा एका अक्षौहिणी सेना भवति। तादृश त्रयोविंशतिः अक्षौहिणी सेनाः स्वीकृत्य सः आगतवान्। नाम कियती सेना इति पश्यन्तु। एवं रीत्या जरासन्धः एकवारं न आगतवान्, द्विवारं न आगतवान्, त्रिवारं न आगतवान्, सः 18 वारम् आगतवान्। 18 वारम् एतावतीं संख्यां संयोज्य युद्धार्थं सः आगतवान् आसीत्। वारं वारं कृष्णः किं करोति इत्युक्ते तेन या सेना आनीता अस्ति खलु तां सर्वामपि सेनां सः संहरति। कृष्णः संहरति, सर्वापि सेनां संहरति, केवलं जरासन्धं परित्यजति। किमर्थं जरासन्धं परित्यजति इत्युक्ते सः कृष्णः चिन्तितवान् मम अवतारः एतदर्थमेव जातः अस्ति दैत्यानां संहाराय। भूमौ भूलोके ये दैत्याः वर्तन्ते तेषां संहारः अपि उद्देश्यमस्ति। तर्हि कृष्णः चिन्तितवान् सामान्यतया कृष्णस्य इतः अग्रे वयं समग्रे श्रीमद्भागवते कृष्णस्य चातुर्यं पश्यामः। एतावत्पर्यन्तं केवलं बाललीलाः वयं श्रुतवन्तः दृष्टवन्तश्च। इतः अग्रे श्रीमद्भागवते कृष्णस्य नैपुण्यं किम् आसीत्, कां कां नीतिं कृष्णः अनुसृतवान्। अधुना कालेपि ये राजनीतिज्ञाः जनाः वर्तन्ते, नाम पॉलिटिशियन्स् इति यस्मिन् विषये वदामः, येषां विषये वयं वदामः, तेषामपि आश्चर्यजनकं कर्म कृष्णः करोति। किमर्थं वारं वारं शिरोवेदना खलु प्रति यदि जरासन्धं सः त्यजति सः पुनः एतादृशीं सेनाम् आनयति, वारं वारं शिरोवेदना। तदपेक्षया एकवारं जरासन्धस्य हत्या भवति चेत् शिरोवेदना परिहृता भवति खलु। कृष्णः एवं न कृतवान्। कृष्णः चिन्तितवान् अहं मथुरायामेव उपविशामि, केवलं जरासन्धं परित्यजामि। जरासन्धः गत्वा किं करोति, पुनः तावतीं सेनां संकलय्य पुनः आगच्छति। नाम अत्रैव उपविश्य सर्वेषां दैत्यानां संहारः कर्तुं शक्यते। कदा? यदि जरासन्धम् एकं परित्यजामि। नो चेत् एते दैत्याः यत्र यत्र वर्तन्ते तत्र सर्वत्र गत्वा तेषां संहारः कर्तव्यः। तदपेक्षया यत्र अहम् उपविशामि तत्रैव जरासन्धः एतान् सर्वानपि आनयति, अत्रैव स्थित्वा तेषां संहारः मया कर्तुं शक्यते इति कृष्णः चिन्तितवान्। परन्तु जरासन्धस्य बुद्धौ एतत् न गतं। सः चिन्तितवान् कृष्णः अन्यान् सर्वान् अपि संहर्तुं समर्थः अस्ति, मां संहर्तुं सः समर्थः नास्ति इत्येव सः स्वयं चिन्तितवान्। अतः वारं वारं गच्छति, पुनः एतावतीं सेनाम् आनयति, कृष्णः तावतीं सेनाम् अत्रैव स्थित्वा संहरति। परन्तु मध्ये एवमपि एकम् उपायं जरासन्धः अनुसृतवान्। जरासन्धः एकेन सह सन्धानं कृतवान्। तस्य नाम आसीत् कालयवनः इति। कालयवनः नाम दैत्यः। तेन सह मैत्रीं कृत्वा सः उभयथापि कृष्णस्य विषये आक्रमणं कर्तुम् उद्युक्तः अभवत्। एकेन भागेन कालयवनः युद्धार्थम् आगच्छति, अपरेण भागेन जरासन्धः युद्धार्थम् आगच्छति। जरासन्धस्य उपायः कः आसीत्? यदि नाम कृष्णबलरामयोः संहारः वा भवति, नो चेत् यादवानां वा संहारः कथञ्चित् भवति, कृष्णः सर्वत्र कथं वा स्थित्वा युद्धं कर्तुं शक्नोति इति मत्वा एकेन भागेन तत्र कालयवनं प्रेरितवान्, अपरस्मिन् भागे स्वयं युद्धार्थम् आगतवान्। कृष्णः
उभयत्रापि रूपद्वयं स्वीकृत्य युद्धं कर्तुं समर्थः अस्ति। यथा गोपीभिः सह नर्तनं करोति सः, गोपिका स्त्रीभिः सह नर्तनं करोति। कथं नर्तनं करोति? बहूनि रूपाणि स्वीकृतवान्। तथा एकेन रूपेण कालयवनेन सह युद्धम्, अपरेण रूपेण जरासन्धेन सह युद्धम् इति उभयतापि युद्धं कर्तुं शक्नोति। परन्तु सः तथा न कृतवान्। तर्हि एतादृशे सन्दर्भे राजा कथं वा स्वनीतिम् उपयुञ्जीत इति बोधयितुं राज्ञां कृते परिपालननीतिः कथं भवति। यथा कथञ्चिदपि कश्चित् राजा स्वप्रजाः न नाशयेत्, तेषां संहारं कर्तुं न इच्छेत् इति बोधयति। तदर्थं सः किं कृतवान् इत्युक्ते स्वकीय पट्टनम् एव इदानीं व्यत्यासं कृतवान्, विश्वकर्माणम् आहूतवान्, समुद्रस्य मध्ये एकं पट्टणं निर्मितवान्। अन्तः समुद्रे नगरं कृष्णः अद्भुतमचीकरत्। अद्भुतं नगरं तत्। दृश्यते यत्र हि त्वाष्ट्रं विज्ञानं शिल्पनैपुणं। त्वष्टा नाम विश्वकर्मा। यस्मिन् नगरे विश्वकर्मणः कलानैपुण्यं द्रष्टुं शक्यते, तादृशं नगरं सः विश्वकर्मणा सह निर्मापितवान् अस्ति। भवतु इदानीं समस्या का भवति इत्युक्ते वयम् इतिहासे तुग्लक् इति कश्चन राजा आसीत् इति वयं शृणुमः। तुग्लक् राजा किं कृतवान्? स्वराजधानीं व्यत्यस्तीकृतवान्। एवमेव यथा कृष्णः कृतवान्। इदानीं मथुरापट्टणम् आसीत्, झटिति द्वारकापट्टणम् इति कृतवान्। तुग्लक् अपि एवमेव कृतवान्, स्वराजधानीं परिवर्तनं कृतवान्। कथं परिवर्तनं? सर्वे तत्र आगच्छन्तु इति उक्त्वा स्वयं गतवान् अश्वमारुह्य। एते जनाः सर्वेपि किञ्चित् किञ्चित् आगत्य मध्ये भोजनादिकं किमपि नासीत्, तेषां रक्षणं नासीत्, प्रजानां रक्षणं नासीत् इति कारणेन बहवः मार्गे मध्यमेव मृताः। यदि किञ्चित् ते प्रयाणं कुर्वन्ति प्रायः नूतनं नगरं प्राप्नुवन्ति। परन्तु तुग्लक् एवं श्रुतवान्, जनाः बहवः मार्गायासेन मरणं प्राप्नुवन्ति इति विज्ञाय पुनः आदेशं प्रेषितवान्, सर्वेपि पुनः प्राचीनं नगरं प्रत्येव आगच्छन्तु, तत्रैव वयं राजधानीं चालयामः इति घोषितवान्। इदानीं गमनसमये एव केचन मृताः, पुनः आगमनार्थमपि केचन मृताः। एवं भवति। गमनागमनार्थमेव जनानां मरणं भवति। एतदर्थमेव यत्र कुत्रापि एतादृशं भवति तुग्लक् राज्यम् इति वदन्ति। परन्तु कृष्णः एतत् कृष्णराज्यं, तुग्लक् राज्यं नास्ति। कृष्णः कथं तेषां राजधानीं परिवर्तितवान् इत्युक्ते तत्र योगप्रभावेण निरीत्वा स्वान् भगवान् नरिः। स्वस्य योगप्रभावेण स्वस्य सामर्थ्यम् उपयोज्य अत्र स्थितान् सर्वान् अपि विना प्रयाणं तत्र सः संस्थापितवान्, परिवर्तनं कारितवान्। एषा अस्ति भगवतः अचिन्त्य अद्भुतशक्तिः। अतः एव वदामि खलु, सः यां काञ्चन चेष्टां करोति चेत् सा चेष्टा अतिमानुषी चेष्टा भवति। तत्र नीतिः का अस्ति इत्येव अस्माभिः चिन्तनीयं। यथा कृष्णः कृतवान् तथा अहमपि करोमि इति न केनापि वक्तुं शक्यते। एवं यदा श्रीकृष्णः द्वारकापट्टणे निवसति तदा तत्र बलरामस्य विवाहः अपि संवृत्तः अस्ति। बलरामस्य पत्नी का? सर्वे जानीमः, रेवती इति। रेवती नाम रेवतः इति कश्चन राजा आसीत् पूर्वं। रेवतः इति राजा, तस्य पुत्री अस्ति रेवती। बहवः राजानः आगत्य भवतः कन्यां
मह्यं देहि इति पृष्टवन्तः। सः चिन्तितवान् कस्मै देया मया कन्या। इदानीं सामान्यतः किं कुर्वन्ति, जन्मकुण्डलीं स्वीकृत्य कस्यचन ज्योतिषकस्य समीपे गच्छन्ति, सः दृष्ट्वा वदति कथं कुण्डली कयोः अत्यन्तं सुलग्नं भवति इति मत्वा सः वदति एतेन सह विवाहः भवतु इति ज्योतिर्वित् सूचयति। अयं रेवतः किं कृतवान् इत्युक्ते, अहं सामान्यं यं कञ्चन ज्योतिर्विदं न पृच्छामि, साक्षात् चतुर्मुखमेव पृच्छामि इति चतुर्मुखस्य समीपे गतवान्। किमर्थमित्युक्ते चतुर्मुखः एव खलु अस्माकं ललाटरेखां लिखति, अतः तस्य समीपे गत्वा यदि पृच्छामि तर्हि समस्या एव नास्ति। अस्याः मम पुत्र्याः कृते योग्यः वरः कः अस्ति, भवता मम पुत्र्याः ललाटे कः वरः इति लिखितम् इति तमेव यदि पृच्छति तर्हि समस्यायाः परिहारः एव भवति इति मत्वा सः तत्र गतवान्। यदा गतवान् तत्र गन्धर्वाः गीतं गायन्ति स्म। अयं चिन्तितवान् मध्ये यदा कश्चन सङ्गीतकार्यक्रमः प्रचलति, मध्ये गत्वा किमर्थं विघ्नः उत्पादनीयः, भवतु एते गीतं गायन्तु समापयन्तु नाम अनन्तरम् अन्तः प्रविशामि इति मत्वा तत्रैव द्वारे स्थितवान्। भवतु सङ्गीतकार्यक्रमः समापितः, अनन्तरम् अग्रे अन्तः प्रविष्टवान्। चतुर्मुखस्य समीपे पृच्छति, बहवः राजानः तेषां सर्वेषां नामानि वदति, एते सर्वेपि राजानः मम पुत्रीं वाञ्छन्ति, अतः मम पुत्रीम् अहं कस्मै ददामि, कृपया वदतु। सः चतुर्मुखः हसति, भोः इदानीं भवता येषां राज्ञां नामानि भवान् वदति ते राजानः इदानीं न सन्ति, ते मृताः। किमर्थमित्युक्ते भवान् कृतयुगे अत्र आगतवान्, सङ्गीतसमाप्तेः समये इदानीं द्वापरयुगः आगतः, ते सर्वेपि राजानः इदानीं न सन्त्येव। किमर्थमित्युक्ते सत्यलोके समय प्रज्ञा भिन्ना भवति, भूलोके समय प्रज्ञा भिन्ना भवति। यथा अस्माकम् एकं दिनं तदेव दिनं पितॄणां कृते नास्ति, तदेव दिनं देवानां कृते नास्ति, एवमस्ति स्थितिः। अय्यो इदानीं किं वा करवाणि तर्हि? तदा चतुर्मुखः वदति, तर्हि इदानीं युगानि सुबहून्यत्र गतानि तव भूपते, बहवः युगाः तत्र गताः, इदानीं तत्र कश्चन अस्ति, तत्र सङ्कर्षणायै मां कन्यां यच्छस्व भूपते। चतुर्मुखः वदति, तव कुमारीं रेवतीं सङ्कर्षणः इति कश्चन अस्ति। सङ्कर्षणः इति नाम इत्यदस्ति, अत्र अण्डर्लैन् कर्तव्यमस्ति अस्माभिः। किमर्थमिति अनन्तरम् अहं वदामि। सङ्कर्षणः इति तस्य नाम बलरामः, बलरामाय ददातु इति वदति। तदनन्तरं पुनः बलरामस्य समीपे रेवतः आगत्य स्वपुत्रीं ददाति। परन्तु इदानीं समस्या का अस्ति इत्युक्ते, बलरामः रेवत्याः पुरतः अत्यन्तं ह्रस्वः इति भाति। किमर्थं? युगानुगुणं तत्र अस्माकं देहस्य औन्नत्यमपि भिन्नं भिन्नं भवति। कृतयुगे यथा देहाः उन्नताः भवन्ति, तदनन्तरयुगे देहाः ह्रस्वाः भवन्ति। त्रेतायां पुनः ह्रस्वः भवति, द्वापरे पुनः ह्रस्वाः भवन्ति, कलियुगे पुनः ह्रस्वः भवति। कलियुगस्य अन्ते तावत् बहवः इतोपि ह्रस्वाः भवन्ति जनाः। तर्हि इदानीं देहस्य विषये सा अत्यन्तं दीर्घा अस्ति, तस्याः पुरतः बलरामः एव अत्यन्तं ह्रस्वः भासते। परन्तु बलरामः एवं कृतवान्, तस्य हस्ते लाङ्गलमस्ति खलु, हलायुधमस्ति, हलायुधेन तां ह्रस्वीकृतवान्। स्वस्य कृते कथं सा योग्या भवति तावत्पर्यन्तं सः तां ह्रस्वां कृतवान्।
अतः एव तस्य नाम अस्ति सङ्कर्षणः इति। कर्षति, देहमपि कर्षति, ऊनीकरोति, दैर्घ्यमपि ह्रस्वीकरोति, औन्नत्यं देहे या उन्नतिः अस्ति उन्नतिमपि सः ह्रस्वीकरोति इति कारणेन तस्य नाम सङ्कर्षणः। सङ्कर्षणः इति नाम पूर्वं गर्गाचार्येणैव कृतमासीत्। रामः इति एकं नाम, सङ्कर्षणः इति एकं नाम। किमर्थं तस्य नाम सङ्कर्षणः इति नाम आसीत् इत्युक्ते, प्रथमम् अयं रामः देवक्याः गर्भे आसीत्। तदनन्तरं दुर्गामाता देवक्याः गर्भात् एतं स्वीकृत्य रोहिण्याः उदरे स्थापयति। अस्मात् गर्भात् सङ्कृष्य एतं रोहिण्याः उदरे स्थापितवती इति कारणेन अस्य नाम सङ्कर्षणः इति। परन्तु इदानीं स्वभार्यामेव सङ्कृष्य स्वसमानं कृतवान्, स्वयोग्यां कृतवान् इति कारणेनापि तस्य नाम सङ्कर्षणः इति, तस्य नाम अत्यन्तं सार्थकमासीत्। एवं रीत्या बलरामस्य रेवत्या सह विवाहः जातः। अनन्तरं यदा श्रीकृष्णः द्वारकापट्टणे वसति, तस्मिन् सन्दर्भे एकः ब्राह्मणः एकं पत्रम् आनयति। सः कस्मात् प्रदेशात् आगतवान् इत्युक्ते कुण्डिनपुरात् आगतवान्। कुण्डिनम् इति एकं पट्टणं, कुण्डिनपुरात् सः ब्राह्मणः आगतवान्। कुण्डिनपुरस्य राजा आसीत् भीष्मकः। भीष्मकस्य 4 वा 5 वा पुत्राः, एका पुत्री। पुत्र्याः नाम एव रुक्मिणी इति वदति। रुक्मिणी श्रीकृष्णं प्रति एकं पत्रं प्रेषितवती। पश्यन्तु, प्रेमपत्रं प्रथमं प्रेषितवती रुक्मिणी। अनन्तरं सर्वे प्रेमपत्राणि प्रेषयितुम् आरब्धवन्तः, परन्तु प्रथमं प्रेषितवती रुक्मिणी। तत्र पत्रे अस्ति, श्रुत्वा गुणान् भुवनसुन्दरसङ्गतांस्ते निर्विश्य कर्णविवरं हरतोऽङ्गतापं रूपं परं भुवनमङ्गलमङ्गलन्ते त्वय्यच्युता विशति चित्तमपत्रपं मे। संबोधनमेव अत्यन्तं सुन्दरमस्ति। हे भुवनसुन्दरा, केवलं सर्वे सुन्दरा इति संबोधनं प्रायः कुर्युः। सुन्दरा सुन्दरी इति तु संबोधनं परस्परं तु प्रचलति, परन्तु भुवनसुन्दरा इति संबोधनं, भुवनमङ्गला इति संबोधनं। हे भुवनसुन्दरा, श्रुत्वा गुणान् संगतान्। अनेके महर्षयः, अनेके मुनयः, अनेके ब्राह्मणाः, अनेके ज्ञानिनः मां प्रति आगत्य उक्तवन्तः, श्रीकृष्णः एव परमसुन्दरः अस्ति, सः एव भुवनसुन्दरः अस्ति। यदा यदा अयं विषयः मम श्रोत्राभ्यां श्रुतः, कर्णविवरम्, अयं विषयः यदा यदा मम कर्णविवरं प्रविष्टः अस्ति, तदा तदा मम हृदये भवानेव आसीत्। रूपं, भवतः रूपं मम हृदये अहं कल्पितवती। अतः इदानीं मम पिता वा मम भ्राता वा एवं चिन्तयन्ति, अहं शिशुपालस्य पत्नी भवेयम् इति। परन्तु अहं शिशुपालस्य पत्नी भवितुं न इच्छामि। मम विषये चिन्तयतु, एषा तु कलियुगस्य कन्या नास्ति खलु, एषा द्वापरयुगस्य कन्या अस्ति। इदानीं अरे एवं कथं लज्जां विहाय सा एव स्वयं पृच्छति मम पतिः भवतु इति। अतः सा वदति, का त्वं मुकुन्द महती गुणशीलरूप विद्यावयो द्रविणधामभिरात्मतुल्यं व्रीडावती कुलवती नवृणीत कन्या कालेन्द्र सिंह नरलोक मनोभिरामम्। यदि एतादृशः वरः लभ्यते,
का वा व्रीडां करोति इति सा वदति। एतादृशः योग्यः वरः यदा लभ्यते, व्रीडा कुत्र, लज्जा कुत्र वा भवितुमर्हति? भवांस्तु सामान्यो वा? नृसिंहः। अस्य अभिप्रायः विवाहः न भवेत् इति विरोधं कर्तुं बहवः जनाः अत्र सन्ति। वस्तुगत्या जरासन्धादयः एतदर्थमेव तत्रापि तिष्ठन्ति। रुक्मिण्याः भ्राता अस्ति रुक्मी इति, सोऽपि न इच्छति न वाञ्छत्येव। यदि कृष्णेन सह रुक्मिण्याः विवाहः चेत् सः न इच्छति। अतः एव सर्वे मिलित्वा शिशुपालस्य विवाहः, शिशुपालेन सह रुक्मिण्याः विवाहः इति निश्चितवन्तः। परन्तु एषा चिन्तितवती, अयं तावत् नृसिंहः, सिंहश्रेष्ठ शब्दस्य श्रेष्ठः इत्यर्थः। एकः अर्थः अयमेव नृसिंहः, अवतारेण अयमेव नृसिंहः अस्ति इति एकः अर्थः। अपरः अर्थः सिंहः नाम श्रेष्ठः। भवतः पुरस्तात् इमे क्षुल्लकाः सन्ति, भवांस्तु नृसिंहः अस्ति, भवान् सिंहः, एते तावत् शृगालाः इत्यभिप्रायः तस्याः अस्ति। अतः एव नृसिंहः इति सम्बोधनं कृतवती। नरलोकमनोभिरामं, समग्रस्य नरलोकस्य अत्यन्तमिष्टः पुरुषः भवान् एव अस्ति। तादृशे सन्दर्भे यदि व्रीडा क्रियते, कार्यं चलति वा? विवाहः कर्तुं शक्यते वा? अतः अहं सर्वां व्रीडां विहाय कुलवती अपि अस्मि। सामान्यतः अयो एवं लज्जां त्यक्तवती, एषा उत्तमकुले न उत्पन्ना, उत्तमः संस्कारः नास्ति, सर्वः कोऽपि नास्ति इति सा वदति। अयं विषयः अन्यस्मिन् विषये भवति। यदि एतादृशः वरः लभ्यते चेत् को वा त्यजति? अहम् एतादृशे कुले उत्पन्ना अस्मि इति कारणेन कथं प्रष्टुं शक्यते? मम कृते तु काचिदपि लज्जा नास्ति। अहम् उत्तमकुले उत्पन्ना अस्मि, तथापि मम लज्जा नास्ति। अहं भवन्तम् इच्छामि। कथं? किमर्थं? महती गुणा शीला रूपा विद्या वयः द्रविणं धाम। एतदपेक्षया कन्या किं वा अधिकम् अपेक्षते? कन्या यदि इच्छति तस्य महत्त्वं किं, तस्य वैशिष्ट्यं किम् इति खलु। सः इंजीनियर् अस्ति वा, सीए अस्ति वा, डॉक्टर अस्ति वा, तस्य महत्त्वं किम् इति पृच्छति, इति पश्यति। तस्मिन् पुरुषे गुणाः सन्ति वा, तस्य शीलं सम्यक् अस्ति वा, चारित्र्यं सम्यक् अस्ति वा, अथवा एतत्तु प्रथममेव पश्यन्ति खलु। यदा फोटो पश्यन्ति प्रथममेव पश्यन्ति कथं रूपवान् अस्ति वा न वा इति, तदा एव ज्ञायते। तर्हि रूपमपि पश्यन्ति। तर्हि विद्या कियत्पर्यन्तं सः अधीतवान् अस्ति, किं डिग्री कृतवान्, मास्टर् डिग्री कृतवान् वा, PhD कृतवान् वा, किं कृतवान्, विद्या का अस्ति इति पश्यन्ति। अपि च अत्यन्तम् आवश्यकमस्ति वयः। कन्यायाः कृते योग्यं वयः तस्य अस्ति वा न वा इति पृच्छन्ति। अपि च द्रविणं नाम धनम्। अस्मिन् काले वक्तव्यं चेत् कति केस् आगच्छन्ति, KS कति भवन्ति, कति सहस्राणि अयं सम्पादयति, कति लक्षाणि अयं सम्पादयति। अतः द्रविणं धनं, धाम नाम गृहं। गृहं कुत्र अस्ति? बेंगलूरु मध्ये अस्ति वा, हैदराबाद् मध्ये अस्ति वा, कुत्र अस्ति? कुत्रचित् ग्रामे अस्ति चेत् उपयोगाय न भवति। कुत्र धाम अस्ति? तर्हि एतत् सर्वं विचिन्त्य विवाहः भवेत् इति इच्छन्ति। एतत् सर्वं तस्मिन् अस्ति। महत्त्वमस्ति, गुणाः सन्ति, शीलम् अस्ति, रूपं वक्तुमेव न शक्यते। सा एव उक्तवती भुवनसुन्दरा इति सम्बोधनं कृतवती। विद्या, चतुष्षष्टिः कलाः अपि तत्र वर्तन्ते। यथा एकस्मिन् दिने अस्माभिः दृष्टम्, अखिलकलाधिगुरुः इति तस्य विषये विशेषणं दत्तम् आसीत्। अखिलासां कलानाम् अधिगुरुः अस्ति, मुख्यगुरुः अस्ति। धनस्य विषये न प्रष्टव्यं। धाम तावत् तस्य गृहं, यत् द्वारकापट्टणे यत् गृहमस्ति तत् सर्वं सुवर्णमयमस्ति।
तादृशी कला कुत्रापि न दृश्यते, द्रष्टुमेव न शक्यते। तर्हि एतादृशः यदि वरः लभ्यते कः वा परित्यजति। अतः अहं व्रीडावती अपि अस्मि, कुलवती अपि अस्मि। अतः एव नरलोकमनोभिरामम् इति वदति। नरलोकः इत्युक्ते नरः इति शब्दस्य अर्थः मनुष्यः इति एकः अर्थः। संस्कृते एतद् वैशिष्ट्यमस्ति, न रीयन्ते इति नराः। रीयन्ते नाम न नश्यन्ति इत्यर्थः। ये न नश्यन्ति तेपि नराः भवन्ति। के न नश्यन्ति? मनुष्यलोके तावत् सर्वेपि नश्यन्ति, वैकुण्ठलोके तावत् जनाः न नश्यन्ति। एकवारं वैकुण्ठं प्रविशन्ति चेत् तत्र पुनरावृत्तिः नास्ति, न नश्यन्ति इति प्रथा अस्ति। अतः नरलोकः इत्युक्ते केवलं ये भूलोके वर्तन्ते तेषां कृते अयं मनोभिरामः अस्ति इति न। नरलोकः नाम यत्र येषां नाशः नास्ति तेषां मुक्तजनानां यः लोकः अस्ति तस्य कृतेपि अयम् अभिरामः अस्ति, अयं सुन्दरः अस्ति इति अन्यः कश्चित् अर्थः अत्र प्रतीयते। अपि च अत्र अन्योपि विषयः वर्तते। महती गुण शील रूप विद्या वयो द्रविण धामभिः आत्मतुल्यम्। अत्र महती गुण, महती इति नारदस्य महती इति कृपया सर्वे म्यूट भवन्तु। अमृता भगिनी किञ्चित् म्यूट। अमृता भगिनी नाम महती गुणः इत्युक्ते महती गुणः, महती इति नारदस्य वीणायाः नाम महती इति। तर्हि महती गुणः, वीणायाः तन्तुं यः वादयति सः नारदः अस्ति। अपि च शीलं, शीलं नाम सदाचारेण प्रख्याताः वर्तन्ते सनकादयः। रूपं, रूपेण प्रख्यातः अस्ति मन्मथः। विद्या, विद्यया प्रख्याता अस्ति सरस्वती। अपि च विद्यावयः इत्यस्ति खलु, तत्र विद्यावयः इत्यस्य विद्या वैद्यपि पदविभागः कर्तुं शक्यते, विद्या आवयाः इत्यपि पदविभागः कर्तुं शक्यते। आवयाः नाम चतुर्मुखः इत्यर्थः। तर्हि विद्या नाम सरस्वती, आवयाः नाम चतुर्मुखः, द्रविणं नाम संपदः अभिमानी अस्ति कुबेरः, धाम नाम तेजः, तेजोवन्तो वर्तेते सूर्यचन्द्रौ। तर्हि अनेन समस्तवाक्येन बहवः देवाः अत्र सङ्गृहीताः सन्ति। महती गुणः नाम नारदः, शीलं सनकादयः, रूपं मन्मथः, विद्या सरस्वती, आवयाः चतुर्मुखः, द्रविणं कुबेरः, धाम नाम सूर्यचन्द्रौ। एते सर्वेपि वदन्ति नारदः, सनत्कुमारः, सनकः, अपि च सरस्वती, चतुर्मुखः, कुबेरः, मन्मथः, सूर्यः, चन्द्रः, एते सर्वेपि देवाः वदन्ति किं वदन्ति? रुक्मिण्याः अत्यन्तम् अनुरूपः वरः इत्युक्ते कृष्णः एव। न केवलम् अहं रुक्मिणी वदन्ती अस्मि, परन्तु एते सर्वेपि देवाः वदन्ति रुक्मिण्याः कृते अयम् अत्यन्तं योग्यः अनुरूपः वरः अस्ति। अतः
व्रीडावती कुलवती नवृणीतकन्या काले नृसिंह नरलोक मनोभिरामम् एतादृशं भवन्तं कापि कन्या परित्यक्तुं न इच्छति इति इमम् अंशम् एतादृशाः बहवः अंशाः श्रीमद्भागवत पुराणस्य वैशिष्ट्यम् एतदस्ति स्वादु पदे पदे प्रत्येकः अपि श्लोकः एतादृशैः अनेकैः अर्थैः गर्भितः भवति। एकस्य श्लोकस्य कृते अनेकान् अर्थान् वयं वक्तुं शक्नुमः। एतत् मम वैशिष्ट्यम् इति नास्ति, अहं वक्तुं शक्नोमि इति नास्ति। अस्माकं प्राचीनाः बहवः आचार्याः व्याख्यानं कृतवन्तः। सर्वाण्यपि व्याख्यानानि प्रायः इदानीम् उपलभ्यन्ते, परन्तु अस्माकं किञ्चिदिव अध्ययनार्थम् उत्साहः भवेत्। यदि उत्साहेन तानि सर्वाण्यपि व्याख्यानानि पश्यामः, अध्ययनं कुर्मः, अवलोकयामः, अवश्यम् एतादृशाः बहवः अर्थाः दृष्टिगोचराः भवन्ति, येन श्रीमद्भागवते इतोप्यधिका श्रद्धा वर्धते। तथा श्रीकृष्णः अनन्तरं कुण्डिनपुरं गत्वा गरुडवाहनः सन् तत्र गत्वा रुक्मिणीम् आनयति। अनन्तरं तत्र मधुवनम् इति एकं क्षेत्रमस्ति। तस्मिन् क्षेत्रे कृष्णः रुक्मिण्या सह विवाहं करोति इति अयं विषयः। अनेन मङ्गलात्मकेन विषयेन अहं मदीयां वाचम् अत्रैव उपसंहरामि। बहवः विषयाः प्रायः वक्तव्याः अपि आसन्, अल्पीयसि समये सर्वेपि वक्तुं न शक्यन्ते इति कारणेन एकस्यां घट्टायां 7 दिवसेषु किं वा वक्तुं शक्नोमि इति चिन्तितवान्। परन्तु केचन प्रधानाः अंशाः स्वीकृत्य वक्तुं शक्यन्ते इत्यपि मत्वा अत्र अग्रे गतवान्। प्रायः दशमस्कन्धस्य पूर्वार्धः इति कश्चन भागः एतावता मया समापितः वर्तते। पश्यामः, भगवतः यदि अनुग्रहः अस्ति, अवकाशः वर्तते, तर्हि एवमेव कदाचित् सावधानेन उपविश्य श्रीमद्भागवतस्य अनुसन्धानं वयं कुर्मः इति वदामि। अहं किञ्चित् निमेषद्वयम् अधिकं स्वीकरोमि। अत्र केचन नूतनाः वर्तन्ते, तैः सह कदाचिदपि अहं न सम्भाषणं कृतवान्। यदि तेषां नामानि वदामि, ते मया सह सम्भाषणं कर्तुं शक्नुवन्ति वा? तत्र मालती भगिनी अस्ति। अत्र भगिनी कुत्रत्या भवति, कुतः आगतवती? बेङ्गलूरुनगरे वास्ति। एवं वा, अस्तु अस्तु। किमपि फीड्बैक् दातुं शक्यते वा मम विषये? इतोपि अग्रे सम्यक् वक्तुं शक्नोति भवान् इति? Okay, I'll try. I'll put. Right now, अथवा अनन्तरमपि प्रेषयितुं शक्नोति? Anantaram. I'll give my feedback Yes, afterwards. Acharya, I cannot speak, सा भगिनी अस्माकं मातुलानि अस्ति आचार्य। ओ Matulani. अस्तु। I अहमेव cannot speak Sanskrit. I cannot speak in Sanskrit. I can just trying to follow. That's it. ओके, अस्तु। I'll give my feedback in English अस्तु, afterwards. अस्तु, Yeah. अस्तु। विजयलक्ष्मी भगिनी। विजयलक्ष्मी भगिनी। सापि मया आहूताम् आचार्य। रमा वेणुरपि च। बहून् अत्र योजितवान् अस्ति। भवतः कृते धन्यवादाः। अस्तु। नमस्कारम् आचार्य। नमस्ते नमस्ते। Excellent, beyond excellent. Actually, I am reading Bhagavatam last 5-6 years. I'm in the 12th canto. I could relate so well, Acharya, and every one of your class. I could pick up something very special in every class. Like, for example, in your first class,
when you mentioned about Draupadi's final understanding that when my 5 husbands or capable husbands are not able to do, how my 5 fingers can help. And when she goes to a Sharanagati, like that, every class had one crown information. Acharya, it was very devotional also for me. And I want to thank Raghunandan for recommending this for me. I can also not speak, but I can understand. Okay. Acharya, Dhanyawad. thank you so much, but you must continue, Acharya. It is so interesting. You cannot stop here. Please, Acharya. You Astu, must astu. continue this. ओके, धन्यवादः। कृष्णार्जुन इति अस्ति नाम। अहं ओत्तुलूरु। Namaste, Mahodaya. नमस्ते। Yeah. Yeah, I'm enrolled in the MA Sanskrit program. I've taken 4 classes, 2 Vyakarana and 2 Sahitya. I'm taking the next Veda one. I think you're teaching that class, right? सत्यं। Next, yeah, Agrima Saptahe. This discourse is very, very nice, like very interesting. I've thoroughly enjoyed all your, classes. So, yeah, thank you very much. ओके ओके, धन्यवादः धन्यवादः। Yeah. अस्तु, अन्ये सर्वेपि मम परिचिताः एव वर्तन्ते इति कारणेन सर्वेषां कृते शुभाशंसनानि वितरन् मदीयां वाचम् अत्रैव उपसंहरामि। यः कोऽपि शान्तिमन्त्रं पठति वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम्। श्री गुरुभ्यो नमः। धन्यवाद आचार्य। कथमस्ति दीपाली भगिनी? बहूनि दिनानि गतानि। आम्, सम्यक् अस्मि महोदय। अस्तु, मिलामः पुनः। धन्यवाद। बहु धन्यवादः धन्यवाद। महोदय। धन्यवादः। बहु धन्यवादः महोदय। धन्यवादः। धन्यवाद महोदय जी। Thank you.